श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। नमोऽस्तु रामाय सलक्ष्मणाय देवे च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। अथ वैनं समुक्षिप्य उपर्युपरि सागरम् अथ वैनं समुक्षिप्य उपर्युपरि सागरम् रामायोपहरिष्यामि पाशं पशुपतेरिव रामायोपहरिष्यामि पाशं पशुपतेरिव अथ वैनं समुक्षिप्य उपर्युपरि सागरम् रामयोपहरिष्यामि पाशं पशुपतेरिव। इति चिन्तां समापन्नः सीताम् अनधिगम्यताम् इति चिन्तां समापन्नः सीताम् अनधिगम्यताम् ध्यानशोकपरीतात्मा चिन्तयामास वानरः ध्यानशोकपरीतात्मा चिन्तयामास वानरः इति चिन्तां समापन्नः सीतामनधिगम्यताम् ध्यानशोकपरीतात्मा चिन्तयामास वानरः। यावत् सीतां हि पश्यामि रामपत्नीं यशस्विनीं यावत् सीतां हि पश्यामि रामपत्नीं यशस्विनीं तावदेतां पुरीं लङ्कां विचिनोमि पुनः पुनः तावदेतां पुरीं लङ्कां विचिनोमि पुनः पुनः यावत् सीतां हि पश्यामि रामपत्नीं यशस्विनीं तावदेतां पुरीं लङ्कां विचिनोमि पुनः पुनः। सम्पाति वचनाच्चापि रामं यद्यानयाम्यहम् सम्पाति वचनाच्चापि रामं यद्यानयाम्यहम् अपश्यन् राघवो भार्याम् निर्दहेत् सर्ववानरान् अपश्यन् राघवो भार्याम् निर्दहेत् सर्ववानरान् सम्पादि वचनाच्चापि रामं यद्यानयाम्यहम् अपश्यन् राघवो भार्यां निर्दहेत् सर्ववानरान्। इहैव नियताहारो वत्स्यामि नियतेन्द्रियः इहैव नियताहारो वत्स्यामि नियतेन्द्रियः न मत्कृते विनश्येयुः सर्वे ते नरवानराः न मत्कृते विनश्येयुः सर्वे ते नरवानराः इहैव नियताहारो
वत्स्यामि नियतेन्द्रियः न मत्कृते विनश्येयुः सर्वे ते नरवानराः अशोकवनिका चेयम् अशोकवनिका चेयम् दृश्यते या महाद्रुमा दृश्यते या महाद्रुमा अशोकवनिका चेयम् अशोकवनिका चेयम् दृश्यते या महाद्रुमा दृश्यते या महाद्रुमा इमाम् अभिगमिष्यामि इमाम् अभिगमिष्यामि न हीयं विचिता मया न हीयं विचिता मया इमाम् अभिगमिष्यामि इमाम् अभिगमिष्यामि न हीयं विचिता मया न हीयं विचिता मया अशोकवनिका चेयम् दृश्यते या महाद्रुमा इमाम् अभिगमिष्यामि न हीयं विचिता मया वसून् रुद्रांस्ततादित्यान् वसून् रुद्रां सदादित्यान् अश्विनौ मरुतोऽपि च अश्विनौ मरुतोऽपि च वसून् रुद्रांस्ततादित्यान् वसून् रुद्रां सदादित्यान् अश्विनौ मरुतोऽपि च अश्विनौ मरुतोऽपि च नमस्कृत्वा गमिष्यामि नमस्कृत्वा गमिष्यामि रक्षसां शोकवर्धनः रक्षसां शोकवर्धनः नमस्कृत्वा गमिष्यामि नमस्कृत्वा गमिष्यामि रक्षसां शोकवर्धनः रक्षसां शोकवर्धनः वसून् रुद्रां सदादित्यान् अश्विनौ मरुतोऽपि च नमस्कृत्वा गमिष्यामि रक्षसां शोकवर्धनः जित्वा तु राक्षसान् सर्वान् जित्वा तु राक्षसान् सर्वान् इक्ष्वाकुकुलनन्दिनीम् इक्ष्वाकुकुलनन्दिनीम् जित्वा तु राक्षसान् सर्वान् जित्वा तु राक्षसान् सर्वान् इक्ष्वाकुकुलनन्दिनीम् इक्ष्वाकुकुलनन्दिनीम् सम्प्रदास्यामि रामाय सम्प्रदास्यामि रामाय यथा सिद्धिं तपस्विने यथा सिद्धिं तपस्विने सम्प्रदास्यामि रामाय सम्प्रदास्यामि रामाय यथा सिद्धिं तपस्विने यथा सिद्धिं तपस्विने जित्वा तु राक्षसान् सर्वान् इक्ष्वाकुकुलनन्दिनीम् सम्प्रदास्यामि रामाय यथा सिद्धिं तपस्विने समुहूर्तमिव ध्यात्वा समुहूर्तमिव ध्यात्वा चिन्तावग्रथितेन्द्रियः चिन्तावग्रथितेन्द्रियः समुहूर्तमिव ध्यात्वा समुहूर्तमिव ध्यात्वा चिन्तावग्रथितेन्द्रियः चिन्तावग्रथितेन्द्रियः समुहूर्तमिव ध्यात्वा समुहूर्तमिव ध्यात्वा चिन्तावग्रथितेन्द्रियः चिन्तावग्रथितेन्द्रियः उदतिष्ठन्महातेज उदतिष्ठन्महातेज हनुमान् मारुतात्मजः हनुमान् मारुतात्मजः उदतिष्ठन्महातेज उदतिष्ठन्महातेज हनुमान् मारुतात्मजः हनुमान् मारुतात्मजः समुहूर्तमिव ध्यात्वा चिन्तावग्रथितेन्द्रियः उदतिष्ठन्महातेज हनुमान् मारुतात्मजः नमोऽस्तु रामाय सलक्ष्मणाय नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः सतेभ्यस्तु नमस्कृत्वा सतेभ्यस्तु नमस्कृत्वा सुग्रीवाय च मारुतिः सुग्रीवाय च मारुतिः सतेभ्यस्तु नमस्कृत्वा सतेभ्यस्तु नमस्कृत्वा सुग्रीवाय च मारुतिः सुग्रीवाय च मारुतिः दिशः सर्वा समालोक्य दिशः सर्वा समालोक्य ह्यशोकवनिकां
प्रति यशोकवनिकां प्रति दिशः सर्वा समालोक्य दिशः सर्वा समालोक्य ह्यशोकवनिकां प्रति यशोकवनिकां प्रति सतेभ्यस्तु नमस्कृत्वा सुग्रीवाय च मारुतिः दिशः सर्वा समालोक्य यशोकवनिकां प्रति स गत्वा मनसा पूर्वम् सगत्वा मनसा पूर्वम् अशोकवनिकां शुभाम् अशोकवनिकां शुभां स गत्वा मनसा पूर्वम् सगत्वा मनसा पूर्वम् अशोकवनिकां शुभाम् अशोकवनिकां शुभाम् उत्तरं चिन्तयामास उत्तरं चिन्तयामास वानरो मारुतात्मजः वानरो मारुतात्मजः उत्तरं चिन्तयामास उत्तरं चिन्तयामास वानरो मारुतात्मजः वानरो मारुतात्मजः स गत्वा मनसा पूर्वम् अशोकवनिकां शुभाम् उत्तरं चिन्तयामास वानरो मारुतात्मजः ध्रुवं तु रक्षो बहुला ध्रुवं तु रक्षो बहुला भविष्यति वनाकुला भविष्यति वनाकुला ध्रुवं तु रक्षो बहुला ध्रुवं तु रक्षो बहुला भविष्यति वनाकुला भविष्यति वनाकुला अशोकवनिका चिन्त्या अशोकवनिका चिन्त्या सर्वसंस्कार संस्कृता सर्वसंस्कार संस्कृता अशोकवनिका चिन्त्या अशोकवनिका चिन्त्या सर्वसंस्कार संस्कृता सर्वसंस्कार संस्कृता ध्रुवं तु रक्षो बहुला भविष्यति वनाकुला अशोकवनिका चिन्त्या सर्वसंस्कार संस्कृता रक्षिणश्चात्र विहिता रक्षिणश्चात्र विहिता नूनं रक्षन्ति पादपान् नूनं रक्षन्ति पादपान् रक्षिणश्चात्र विहिता रक्षिणश्चात्र विहिता नूनं रक्षन्ति पादपान् नूनं रक्षन्ति पादपान् भगवानपि सर्वात्मा भगवानपि सर्वात्मा नातिक्षोभं प्रवाति वै नातिक्षोभं प्रवाति वै भगवानपि सर्वात्मा भगवानपि सर्वात्मा नातिक्षोभं प्रवाति वै नातिक्षोभं प्रवाति वै रक्षिणश्चात्र विहिता नूनं रक्षन्ति पादपान् भगवानपि सर्वात्मा नातिक्षोभं प्रवाति वै संक्षिप्तोऽयं मयात्मा च संक्षिप्तोऽयं मयात्मा च रामार्थे रावणस्य च रामार्थे रावणस्य च संक्षिप्तोऽयं मयात्मा च संक्षिप्तोऽयं मयात्मा च रामार्थे रावणस्य च रामार्थे रावणस्य च सिद्धिं वे संविधास्यन्ति सिद्धिं मे संविधास्यन्ति देवासश्चिद्गणास्त्विह देवासर्षिगणास्त्विह सिद्धिं मे संविधास्यन्ति सिद्धिं मे संविधास्यन्ति देवासर्षिगणास्त्विह देवासर्षिगणास्त्विह संक्षिप्तोऽयं मयात्मा च रामार्थे रावणस्य च सिद्धिं मे संविधास्यन्ति देवासर्षिगणास्मिह ब्रह्मा स्वयंभूर्भगवान् ब्रह्मा स्वयंभूर्भगवान् देवाश्चैव दिशन्तु मे देवाश्चैव दिशन्तु मे ब्रह्मा स्वयंभूर्भगवान् ब्रह्मा स्वयंभूर्भगवान् देवाश्चैव दिशन्तु मे देवाश्चैव दिशन्तु मे सिद्धिमग्निश्च वायुश्च सिद्धिमग्निश्च वायुश्च पुरुहूतश्च वज्रभृत् पुरुहूतश्च वज्रभृत् सिद्धिमग्निश्च वायुश्च सिद्धिमग्निश्च वायुश्च पुरुहूतश्च वज्रभृत् पुरुहूतश्च वज्रभृत् ब्रह्मा स्वयंभूर्भगवान् देवाश्चैव दिशन्तु मे सिद्धिमग्निश्च वायुश्च पुरुहूतश्च वज्रभृत् वरुणः
पाशहस्तश्च वरुणः पाशहस्तश्च सोमादित्यौ तथैव च सोमादित्यौ तथैव च वरुणः पाशहस्तश्च वरुणः पाशहस्तश्च सोमादित्यौ तथैव च सोमादित्यौ तथैव च अश्विनौ च महात्मानौ अश्विनौ च महात्मानौ मरुतः सर्व एव च मरुतः सर्व एव च अश्विनौ च महात्मानौ अश्विनौ च महात्मानौ मरुतः सर्व एव च मरुतः सर्व एव च वरुणः पाशहस्तश्च सोमादित्यौ तथैव च अश्विनौ च महात्मानौ मरुतः सर्व एव च सिद्धिं सर्वाणि भूतानि सिद्धिं सर्वाणि भूतानि भूतानां चैव यः प्रभुः भूतानां चैव यः प्रभुः सिद्धिं सर्वाणि भूतानि सिद्धिं सर्वाणि भूतानि भूतानां चैव यः प्रभुः भूतानां चैव यः प्रभुः दास्यन्ति मम ये चान्ये दास्यन्ति मम ये चान्ये यदृष्टाः पतिगोचराः यदृष्टापदिगोचराः दास्यन्ति मम ये चान्ये दास्यन्ति मम ये चान्ये यदृष्टाः पतिगोचराः यदृष्टापदिगोचराः सिद्धिं सर्वाणि भूतानि भूतानां चैव यः प्रभुः दास्यन्ति मम ये चान्ये यदृष्टापदिगोचराः तदुन्नसं पाण्डरदन्तमव्रणम् तदुन्नसं पाण्डरदन्तमव्रणम् शुचिस्मितं पद्मपलाशलोचनम् शुचिस्मितं पद्मपलाशलोचनम् तदुन्नसं पाण्डरदन्तमव्रणम् तदुन्नसं पाण्डरदन्तमव्रणम् शुचिस्मितं पद्मपलाशलोचनम् शुचिस्मितं पद्मपलाशलोचनम् द्रक्ष्ये तदार्यावदनं कदान्यवम् द्रक्ष्ये तदार्यावदनं कदान्वहम् द्रक्ष्ये तदार्यावदनं कदान्वहम् द्रक्ष्ये तदार्यावदनं कदान्वहम् प्रसन्नताराधिपतुल्यदर्शनम् प्रसन्नताराधिपतुल्यदर्शनम् द्रक्ष्ये तदार्यावदनं कदान्वहम् द्रक्ष्ये तदार्यावदनं कदान्वहम् प्रसन्नताराधिपतुल्यदर्शनम् प्रसन्नताराधिपतुल्यदर्शनम् तदुन्नसं पाण्डरदन्तमव्रणम् शुचिस्मितं पद्मपलाशलोचनम् द्रक्ष्ये तदार्यावदनं कदान्वहम् प्रसन्नताराधिपतुल्यदर्शनम् क्षुद्रेण पापेन नृशंसकर्मणा क्षुद्रेण पापेन नृशंसकर्मणा क्षुद्रेण पापेन नृशंसकर्मणा क्षुद्रेण पापेन नृशंसकर्मणा सुदारुणालङ्कृतवेषधारिणा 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 बलाभिभूता ह्यबला तपस्विनी बलाभिभूता ह्यबला तपस्विनी बलाभिभूता ह्यबला तपस्विनी बलाभिभूता ह्यबला तपस्विनी कथं नु मे दृष्टिपथेद्य सा भवेत् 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 क्षुद्रेण पापेन नृशंसकर्मणा सुदारुणालङ्कृतवेषधारिणा बलाभिभूता ह्यबला तपस्विनी कथं नु मे दृष्टिपथेद्य सा भवेत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे हनुमन्निर्वेदो नाम त्रयोदशः सर्गः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः।